अथ षडशीतितमः सर्गः तदा वृत्रबधं सर्वमखिलेन स लक्ष्मणः कथयित्वा नरश्रेष्ठः कथाशेषं प्रचक्रमे ततो हते महावीर्ये वृत्रे देवभयङ्करे ब्रह्महत्यावृतः शक्रः संज्ञां लेभेन वृत्रः सोऽन्तमाश्रित्य लोकानां नष्टसंज्ञो विचेतनः कालं तत्रावसत् कञ्चित् वेष्टमान इवोरगः अथ नष्टे सहस्राक्षे उद्विग्नमभवज्जगत् भूमिश्च ध्वस्तसङ्काशा निःस्नेहा शुष्ककानना निःस्रोतसस्ते सर्वे तु ह्रदाश्च सरितस्तथा संक्षोभश्चैव सत्त्वाना मना वृष्टिकृतोऽभवत् क्षीयमाणे तु लोकेऽस्मिन् सम्भ्रान्तमनसः सुराः यदुक्तं विष्णुना पूर्वम् तं यज्ञं समुपानयन् ततः सर्वे सुरगणाः सोपाध्यायाः सहर्षिभिः तं देशं समुपाजग्मुर्यत्रेन्द्रो भयमोहितः ते तु दृष्ट्वा सहस्राक्ष मावृतं ब्रह्महत्यया तं पुरस्कृत्य देवेश मश्वमेधं प्रचक्रिरे ततोऽश्वमेधः सुमहान् महेन्द्रस्य महात्मनः ववृते ब्रह्महत्यायाः पावनार्थं नरेश्वर ततो यज्ञे समाप्ते तु ब्रह्महत्या महात्मनः अभिगम्याब्रवीद्वाक्यम् क्व मे स्थानं विधास्यथ ते तामूचुस्ततो देवास्तुष्टाः प्रीतिसमन्विताः चतुर्धा विभजात्मान मात्मनैव दुरासदे देवानां भाषितं श्रुत्वा ब्रह्महत्या महात्मनाम् सन्दधौ स्थानमन्यत्र वरयामास दुर्वसा एकेनांशेन वत्स्यामि पूर्णोदासु नदीषु वै चतुरो वार्षिकान् मासान् दर्पघ्नी कामचारिणी भूम्यामहं सर्वकाल मेकेनांशेन सर्वदा वशिष्यामि न सन्देह सत्येनैतद्ब्रवीमि वः योऽयमैषस्तृतीयो मे स्त्रीषु यौवनशालिषु त्रिरात्रं दर्पपूर्णासु वशिष्ये दर्पघातिनी हन्तारो ब्राह्मणान्ये तु मृषा पूर्वमदूषकान् तांश्चतुर्थेन भागेन संश्रयिष्ये सुरर्षभाः प्रत्यूचुस्तां ततो देवा यथा वदसि दुर्वसे तथा भवतु तत्सर्वं साधयस्व यदीप्सितम् ततः प्रीत्यान्विता देवाः सहस्राक्षं भवन्दिरे विज्वरः पूतपाप्मा च वासवः समपद्यत प्रशान्तं च जगत्सर्वं सहस्राक्षे प्रतिष्ठिते यज्ञं चाद्भुतसङ्काशं तदा शक्रोऽभ्यपूजयत् ईदृशो ह्यस्वमेधस्य प्रभावो रघुनन्दन यजस्व सुमहाभाग
हयमेधेन पार्थिव इति लक्ष्मणवाक्यमुत्तमम् नृपतिरतीव मनोहरं महात्मा परितोषमवापहृष्टचेताः स निशम्येन्द्रसमानविक्रमौजाः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे षडशीतितमः सर्गः।